प्रातिमिश्राणि च एतानि पुरीतानि संवत्सरिकदिवसा साधसङ्कल्पकाले भवन्ति। नमः विष्णुर्विष्णुर्विष्णुः शुक्लमो विष्णु शशिवर्णचतुर्भुजं प्रसन्नवदनाय सुमति सकलकल्याणं भान्यत्रयायति पुरुषोत्तमं जनितं वदामि गणाय हरि शङ्करदापा नागसूत्र नागसूत्रस्य श्रीमान् तन्मे मन शिव संकल्पमस्तु, तन्मे मन शिव संकल्पमस्तु। दक्षिणाभिमुखं कृत्वा पत्रस्थाने सरन्दिनो नमः। कलशनीकादिश्रीदेवां पत्रस्थाने सरन्दिनो नमः। ब्रह्मसूत्रस्य स्वामीच देवराजराजपत्रस्थाने सन्धिनो नमः। कवितामहरङ्गामहृदास पत्रस्थाने सन्धिनो नमः। बुद्धप्रपितामहन सर्वे एकारणापत्रस्थाने लूढामृतो भवन्तु। एते वैमित्र देवादासविनवस्वानि हे कलशनिका विनवस्वानि हे वासुदास विनवस्वानि हे देवदास विनवस्वानि हे दासदास विनवस्वानि हे पिण्डपरिगन्ध गन्धधरद्रादशालितविष्टाकरी सर्वभूतानन्दामि होपयेष्यं देवराजास बहादुरदास दासदासन पिण्डपरिगन्ध सदानमो नमः। गोकुलं रससन्नुतमैषाकलमग्रहणं सर्वदेहेन हणं सर्वदेहेन धूपयं प्रतिशतहं देवरादास बहादुरदास दासदासन पिण्डप्रधूप सदानमो नमः। ईश्वरदेवचैतानि सन्तुष्टवृतोपः देवरादास बहादुरदास दासदासन पिण्डपरि दीपस्पदानमो नमः। कुशपुष्पाकरं कृत्वा विष्णुर्दैः इत्यादि एवं प्रवगतहं विधि विशेषं विशिष्टाया पूर्यावृतोः देवरादास बहादुरदास दासदासन इदमामामन्नं घृतादि नानापकरणं सहितं यथाबलजिष्टाभ्यं सदारुणमः। नमस्कार आगच्छन् महाभागा विश्वे देवावरप्रदा ये चास्य श्राद्धे सावधाना भवन्तु ते। इन्नु आवपामि आव अभिजीवी ସେପଟେ ଯେଉଁ ଆମେ ଆଗରୁ କିଣିଥିଲି ସେଟା 2014 କିଣିଥିଲି। ଜଲ୍ଦି ପକ ଭାଗିଭ୍ୟ ନମଃ। ଈଶ୍ୱର ନମଃ। ପିଣ୍ଡପରିଅର୍ଘ୍ୟ ସଦାରୁଣ ନମଃ। ଦିଅ ଗୋଟିଏ ଅଶ୍ୱନଗୀତାହಂ ରଗ୍ରସୂତ୍ରସ୍ୟାହಂ ଅଶ୍ୱନଗୀତାହಂ माधुदास ईश्वरण देवो नमः। देवराजास ईश्वरण देवो नमः। पिण्डपरिअर्घ्य सदारुण नमः। बहादुरदास ईश्वरण देवो नमः। पिण्डपरिअर्घ्य सदारुण नमः। बुद्धप्रपितामहानन्द दासदास ईश्वरण देवो नमः। पिण्डपरिअर्घ्य सदारुण नमः। ईशाकरमग्रहणं सर्वदेहेन धूपयं मधुसदः पिण्डपरि धूपस्वदारो नमः। गोकुलं समर्पयामि नमः। धूपद वनस्पतिरसादिभ्यो गन्धादिवसमनहरम् अत्रयं सर्वदेवानां धूपयं मधुसदः पिण्डपरि धूपस्वदारो नमः। देवचैतानि विभागेन सन्तुष्टवृतोभवः पिण्डप्रदीपस्वदारो नमः। पिण्डपदीपस्वदारो नमः। चन्द्र सूर्यज्योति देवचैतानि विभागेन सन्तुष्टवृतोभवः पिण्डपरि दीपस्वदारो नमः। अस्तु पितामह इदमामामन्नं पिण्डवलिपि लोकगलितं यथावजिष्टाभ्यं सदारो नमः। नमस्कार आगच्छन्तु महाभागा विश्वेदेवावरप्रदा ये चास्य विशेषार्थे सावधाना भवन्तु ते।